प्रातः स्मरामि गणनाथम् अनाथबन्धुम् सिन्धूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यम्। प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलम् अखिलम् च वरम् ददानम् तम् तुन्दिलम् द्विरसनाधिप यज्ञसूत्रम् पुत्रम् विलासचतुरम् शिवयोः शिवाय। प्रातर्भजामि अभयदम् खलु भक्तशोकदावानलम् गणविभुम् वरकुञ्जरास्यम् अज्ञानकाननविनाशन हव्यवाहम् उत्साहवर्धनम् अहम् सुतम् ईश्वरस्य। श्लोकत्रयमिदम् पुण्यम् सदा साम्राज्यदायकम् प्रातरुत्थाय सततम् यः पठेत् प्रयतः पुमान्। इति श्रीगणेश प्रातःस्मरणस्तोत्रम्।